सदा सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्दा गोपिकाजीवनस्मरणम् गो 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 नारायण अखिलगुरो भगवन् नमस्ते नारायणीयम् दशक हदिनैदशक फिफ्टीन् कपिलोपदेशम् मतिरिहगुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादिः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतानि अपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरितित्वम् देवहूत्यैन्यगादिः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साप्यपेयात् कपिलतनुरिति त्वं विमलमतिरुपाप्तैरासना ज्यैर्मदङ्गम् गरुडसमधिरूढम् दिव्यभूषायुधाकम् रुचितुलिततमालम् शीलयेतानुवेलम् कपिलतनुरितित्वं देवहूत्यैन्यगादी। मम गुणगणलीला कर्णनै कीर्तनाद्यैर्मि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिस्साहि मृत्योर्विजेत्री कपिलतनुरिति त्वम् देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितात्तैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्य भक्तः कपिलतनुरिति त्वम् देवहूत्यैन्यगादीः युवतिजठरखिन्नो जातबोधोप्यकाण्डे प्रसवगलितबोधपीडयो लङ्घ्यबाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरितित्वम् देवहोत्यैन्यगादिः पितृसुरगणयाजी धार्मिको यो गृहस्थ स च निपतति काले दक्षिणाध्वोपगामी मयिनिहितमकामम् कर्मतो दपथार्थं कपिलतनुरितित्वं देवहोत्यैन्यगादी इति सुविदितवेद्याम् देवहे देवहूतिम् कृतनुतिमनुगृह्य त्वम् गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थम् वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिम् सकलभयविनेत्रीम् सर्वकामोपनेत्रीम् वदसि खलु दृढम् त्वम् तद्विधूयामयान्मे गुरुपवनपुरेश त्वयि नारायणा अखिलगुरो भगवन् नमस्ते